हरि ओम नमस्कारः सर्वेषां स्वागतं सर्वेभ्यः नमः। ओम आनंदमयी चैतन्यमयी सत्यमयी परमे ओम नमो भगवते ओम तत्सत्। आम् वयं श्रीमदरविन्दस्य जीवनं वयं पश्यन्तः स्मः। तत्र तस्य कारागारवासः इति वयम् आरम्भं कृतवन्तः। तत्र द्वितीयः विभागः अस्ति। भगवान् यदा श्रीमदरविन्दः ध्यानमग्नः आसीत् तदा श्रीकृष्णः एव साक्षात् आगत्य तं प्रति उक्तवान् इति वयं तत्र सम्भाषितवान् इति। यदा अहं किमर्थमत्र आगतवान्, भवान् किमर्थं मां न रक्षितवान् इति भगवन्तं यदा अरविन्दः पृष्टवान् तदा सः एव तस्मिन् ध्यानसमये निरीक्षतु अहं वदामि इति उक्तवान् इति। अनन्तरं सः आगत्य तत्र एतत् सर्वम् अन्तः इत्युक्ते अन्तस्थः तत्र सः ज्ञातवान्, अन्तः एव तत्र सः सर्वमपि ज्ञातवान् इति वयं गतसप्ताहे पठितवन्तः। तत्रैव भगवान् इतोपि तत्र कापि शक्तिः मम कार्यं निरोद्धुं न शक्नोति, भवान् इतः बहिः भविष्यति, अतः भवता किं करणीयमिति अन्तः भवति स्थित्वा अहमेव सूचयामि, तत् केवलं ज्ञातुं भवान् प्रयत्नं करोतु। अहमेव नारायणः, अहमेव वासुदेवः, मम संकल्पस्य विघातः न भवत्येव, अतः एतस्मात् अहं प्रकटीभवामि, तदर्थं मार्गनिर्माणं भवान् करोतु। यतः अहं अरविन्द सर्वत्र अहमस्मि, सर्वं मयि अस्ति, सर्वम् अहमेव। अतः तत्र यदा सर्वे जानीयुः तथा किं कथं मामपि कथम् अवगमनं कथं जीवनीयम् इत्यादिकं भवता एव वक्तव्यम्। तदर्थं भवतः आवश्यकता अस्ति। एषः सनातनधर्मः, भवता रक्षणीयः अपि। तिरोन्मुखः मा भवतु, अग्रे सरतु, भवतः अपेक्षाः समये पूर्यन्ते इति भगवान् उक्तवान्। ततः वयं पठितवन्तः, यत्र पश्यति तत्र सर्वत्र सः वासुदेवम् एव पश्यन् अस्ति। तदा तस्य अनन्तरं वदन्ति स्वामी विवेकानन्दः आगतवान् इत्युक्ते तावता एव स्वामी विवेकानन्दस्य प्राणत्यागः अभवत् तत्र। तदापि तस्य आत्मा आगत्य श्रीमदरविन्देन सह कारागारे मिलित्वा 15 दिनानि चर्चां कृतवान्। द्वयोर्मध्ये चर्चा आसीत् इति विशेषः एषः अस्माभिः ज्ञातव्यः अस्ति। हे अरविन्द, विवेकानन्दः वदति इति वयं पश्यामः। देशभक्त्या आवेशपूर्णान् भवतः प्रसङ्गान् पत्रिकासु निबन्धान्, तत्र भवतः आशयान् सर्वमपि अहं ज्ञातवान्। मयि भवतः विद्यमानः अभिमानः अपि मया लक्षितः, अतः भवतः अभिमानः एव माम् अत्र आनीतः। भवतः देशभक्तिः गरीयसी एव, परन्तु ततोपि महत्तरम् आध्यात्मिकचिन्तनम् अस्ति। देशभक्तेः अपेक्षयापि तत्र आध्यात्मिकचिन्तनं करणीयम्। ब्रह्म सत्यं जगन्मिथ्या जीवो ब्रह्मैव न अपरः इति भवान् जानात्येव। अरविन्द, अद्य आध्यात्मिक भिक्षा प्राप्ति निमित्तं सर्वं विश्वं सर्वमपि भारतं प्रति पश्यन् अस्ति। अतः भारतात् एव आध्यात्मिक तत्र नियमान् आध्यात्मिक ज्ञानं
निरीक्षमाणः अस्ति। तेन भारतदेशे सकलजातिभ्यः आध्यात्मिकभिक्षा देया अस्ति। मानवानाम् अपेक्षितः आदर्शः उत आशयः अत्रैव लभ्यते इति पाश्चात्यपण्डिताः अपि इदानीं ज्ञातवन्तः। तेषाम् अपेक्षितं सर्वमपि अस्माकं संस्कृतवाङ्मये वेदान्तशास्त्रेषु दर्शनेषु निक्षिप्तम् अस्ति। तत् युगेभ्यः आगता अस्माकम् आनुवंशिकी सम्पत्। एताम् इतोपि अग्रे नयतु। आम्, इतोपि भवान् पुरो नेतव्या भवता नेतव्या अस्ति इति विवेकानन्दः उक्तवान्। अत्र अरविन्दस्य प्रश्नः, तस्य सम्भाषणमस्ति तत्र पुनः सापि भारतीय वेदान्तभेरिम् आध्यात्मिक शङ्खध्वनिं च श्रावितवान् पाश्चात्यदेशेषु भवान्, पाश्चात्यदेशान् सम्मोहितान् कृतवान् भवान् इति विवेकानन्दं वदति। अतः स्वामिने विवेकानन्दाय प्रणामः, नमः इति उक्त्वा भवतः दर्शनं मम सन्तोषदायकम्। एतस्याः सृष्टेः मूलभूतः आदर्शः कोऽपि स्यादेव किल। जगत् सर्वं मिथ्या इति भवतः वचनेन मम सहमतिः नास्ति, क्षम्यतु। एषा सृष्टिः अपि तस्मात् परमात्मनः एव उद्भूता चेत् लोकः एतावत्या निराशया किमर्थम् अस्ति? एतम् अभिप्रायं परिवर्तयितुं वयं न पारयामः वा? अत्रैव पारमार्थिकसत्यस्य आविष्करणं न भवति वा? एषा सृष्टिः मिथ्या चेत् एषा अनन्तकोटिजीवराशिः किमर्थम् अत्र किं करोति? एतस्याः शक्तिः किम्? जीवकोटेः शक्तिः किं कर्तुम्? अस्माकम् इतोपि अज्ञातः कश्चन तात्विकः अंशः अत्र जागर्ति, अत्र अस्ति इति मम चिन्तनम् इति अहं मन्ये। अत्र कुतो वा बुभुक्षया जनाः पीडिताः सन्ति? परमं सत्यं यदस्ति तदुद्दिश्य एव वेद ऋषयः उल्लेखितवन्तः सर्वमपि, न तत्र सन्देहः। किन्तु तत् परमं सत्यम्। एषा सृष्टिः च द्वयमपि भिन्नं वा न वा? अस्माभिः करणीयं किमपि अस्ति वा न वा? एतां भूमिम् अपि भगवान् स्वस्थानं कर्तुं न शक्नोति वा? एतयोः उभयोः मध्ये इत्युक्ते पारमार्थिकता अत्र लौकिकता, एतत् द्वयोः मध्ये सेतुनिर्माणं न शक्यते वा? एते मम पुरतः विद्यमानाः प्रश्नाः। एतेषाम् उत्तरसाधने मम उत्तरदायित्वम् अस्ति इति अहं चिन्तयामि इति। इतोपि किञ्चित् अहं वक्तुमिच्छामि। अतः भगवान् सृष्टिं अत्र कृतवान् इत्युक्ते एते एवमेव दुःखेन एव भवन्तु इति तु नास्ति। तस्य उद्देशः कः? अतः आध्यात्मिकचिन्तनं वयं पूर्वं पठितवन्तः। तत्र यदि उदरमेव पूर्णं नास्ति, सः भगवतः विषये किं चिन्तयति इति विवेकानन्दः चिन्तितवान्। इत्युक्ते एतद्वयमपि भिन्नम् इति विवेकानन्दस्य आशयः आसीत्। किन्तु तत् कथम्? एतद्वयोः मध्ये कापि तत्र सेतुः न भवति वा? वारधिः नास्ति वा? द्वयोः मेलनं न भवति वा इति अरविन्दस्य यः सन्देहः अस्ति सः विवेकानन्दस्य पुरतः स्थापितवान्। साधु अरविन्द, साधु। विवेकानन्दः वदति, अहम् एतावता पारमार्थिकसत्यम् उद्दिश्य वैदिकविज्ञानम् उद्दिश्य जनजागरणं कर्तुं प्रयत्नं कृतवान्। दरिद्रान् उद्धर्तुमपि प्रयत्नं कृतवान्। एतौ द्वौ अपि भिन्नौ इति मम अभिप्रायः आसीत्। इदानीं पारमार्थिकसत्यस्य व्यावहारिकप्रपञ्चे मेलनं कर्तुं प्रयत्नः करणीयः इति भवतः भावनायाः मम अभिनन्दनम्। भवतः यत्नं भवान् अनुवर्तयतु। मम आशीः भवतः
सदा भवति एव उत्तिष्ठ जागृहि प्राप्यवरा निबोध इति विवेकानन्दः उक्तवान् इति। एवम् एतत् 15 दिनानि यदभवत् तस्य सारांशं वयं पठितवन्तः, प्रायः वयं सर्वे अवगतवन्तः इति चिन्तयामि। विवेकानन्दस्य विचारस्य श्रीमद् अरविन्दस्य विचारस्य यः स्वल्पः भेदः, अतः श्रीकृष्णः अपि तस्मिन् अस्माकम् अरविन्दे अपि प्रविष्टवान् इति अपि वयं तत्र एतस्य साधना वयम् अग्रे इतोपि एतद् विषये स्पष्टं ज्ञास्यामः। एवम् एतस्य चिन्तनं एतस्य जीवनं कारागारे प्रचलति स्म। तत्र अरविन्दः तत्र कारागारे बद्धः इति बहिः अपि कोलाहलः प्रचलति। तर्हि तत्र वस्तुतः बुद्ध्या नेरारोपणम् अथवा अपराधारोपणं कृत्वा अरविन्दं कारागारे स्थापितवन्तः इति कृत्वा प्रसिद्धं न्यायवादिनम् एते अरविन्दपक्षतया तत्र वादं कर्तुं तत्र न्यायालये एकं तत्र प्रमुखं न्यायवादिनं ते आह्वयन्ति, किन्तु अरविन्दस्य पक्षे कोऽपि न्यायवादी नास्ति इति एतद्विषये किम् अभवत् अग्रे इति किञ्चित् न्यायालयस्य विषये वयम् अग्रे पश्यामः। एतावता स्वस्ति। एतत् अत्यन्तं मुख्यमस्ति, ज्ञातव्यः विषयः अद्य आगतः अस्ति, सर्वे अवगतवन्तः इति चिन्तयामि। सन्तोषः, धन्यवादः। ओम नमो भगवते श्री अरविन्दाय। ओम तत्सत्। जयतु जयतु भारतम, जयतु जयतु संस्कृत।